सीताशक्तिः श्रीमद्हनुमान् कीलकम् श्रीरामचन्द्रप्रीत्यर्थे श्रीरामरक्षास्तोत्रजपे विनियोगः। ध्यानम् ध्यायेदाजानुबाहुम् धृतशरधनुषम् बद्धपद्मासनस्थम् पीतं वासोवसानम् नवकमलदलस्पर्धिनेत्रम् प्रसन्नम् वामाङ्कारूढसीतामुखकमलमिलल्लोचनम् नीरदाभम् नानालङ्कारदीप्तम् दधतमुरुजटामण्डलम् रामचन्द्रम् चरितम् रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरम् पुंसाम् महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामम् रामम् राजीवलोचनम् जानकीलक्ष्मणोपेतम् जटामुकुटमण्डितम् सासितूणधनुर्बाणपाणिम् नक्तम् चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतमजम् विभुम् रामरक्षाम् पठेत् प्राज्ञः पापघ्नीम् सर्वकामदाम् शिरो मे राघवः पातु भालम् दशरथात्मजः। कौसल्ये